भद्रं दधातु। ॐ भद्रं कर्णेभिः श्रीयामदेवः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्ट्वागुंसस्तनूभिः वशेमदेवहिदैर्यदायुः। स्वस्ति न इन्द्रो वृद्धस्रवः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्ष्यो अजिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्ति। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं भर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वदमि सत्यं वदमि अवत्वं माम् अववक्तारम् अवसोदारम् अवधादारम् अवधादारम् अवानोदारमवशिष्यम् अवपश्चात्ताद अवपुरस्ताद अवोत्तरात्ताद अवदक्षिणात्ताद अवजोर्ध्वात्ताद अवाधरात्ताद सर्वतो मां पाहि पाहि समन्ताद। त्वं वाङ्मयस्त्वं चिन्मय त्वमानन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाधिदेयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वं जगदिदं द्वयिलयमेष्यति सर्वं जगदिदं द्वयि प्रत्येति। त्वं भूमि रामो नलो निलो नभत्वं चत्वारि वहात्पराणि त्वं गुणत्रयाधीर त्वं अवस्थात्रयाधीर त्वं देहत्रयाधीर त्वं कालत्रयाधीर त्वं मूलाधारस्थिरोऽसि नित्यं त्वं शक्तित्रयात्मक त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मस्तं विष्णुस्तं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमस्त्वं ब्रह्म भूर्भुवस्सुवरों। गणादिं पूर्वमुच्चार्य वन्दादिं स्थलनन्तरम् अनुस्वार परतर अर्धे तुलसीदं तारेण ऋद्धम् एतत्तव मनस्वरूपम्। गकार पूर्वरूपम् अकारो मध्यमरूपम् बिन्दुरुत्तररूपम् नादसंसारम् सगंहिता सन्धि सैषा गणेश विद्या गणगणेशि निजद्गायत्री छन्द गणपतिर्देवता। ॐ गं गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं वाशमङ्कुशधारिणं जलं च भरतं हस्ते विप्राणं मोषगध्वजम् रक्तं लम्बोदरं शुक्लकर्णकं रक्तवाससं रक्तगन्धारिरक्ताङ्गं रक्तपुष्पैः सपोहितम् भक्तारुकं विनं देवं जगत्कारणमच्युतं मावद्भूतं सुहृत्यादो प्रगतेः पुरुषात् परम्। एवं ध्यायति यो नित्यं स योगी योगिनं वर। नमो प्रापपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशाय शिवसुताय श्रीभद्रमूर्तये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ गं गणपतये नमः। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ